गणेशपुराणम् क्रीडाखण्ड षट्त्रिंशोऽध्यायः देवाङ्गनाभिवरप्रदानम्। गृत्समद्वाच सह्याद्रिपर्वते देवो न्यवस्गिरिजायुतः स्वगणैर्मुनिभिर्युक्तः पुण्यक्षेत्रे महाबले। दिदृक्षुप्रययौ तत्र ब्रह्मालोकपितामहः पत्नीद्वयसमयुक्तो देवगन्धर्वकिन्नरैः। दृष्ट्वा तु शङ्करं पूज्य स्वाभिप्रायं न्यवेदयत्। आकारयामास तदा परामर्शेत् सदाशिवः। जगदग्निं वसिष्ठं च मार्कण्डेयं च नारदम्। कपिलं पुलहं कण्वं विश्वामित्रं त्रितं द्वितम्। त आययुः शिवाहुता अन्ये सर्वा दिदृक्षवः। उषःकाले मुहूर्तं ते निष्कास्य प्रारभन्मखम्। त्वरावन्तोत विस्मृत्य पूजां वैनायकीं शुभां। सावित्रीं गृहकार्येषु सक्तां त्यक्त्वा मुनीश्वराः। गायत्रीमुपवेश्यैव पुण्याः वाचनं च ते। कारयित्वाभ्युदयिकं मातृपूजनपूर्वकम्। अस्तापयन्नग्निकुण्डे यावद्वैश्वानरं च ते। सावित्री तावदायातारम्भं दृष्ट्वा रुषान्विता। उवाच क्रोधरक्ताक्षी वीक्ष्य सर्वान् सभासदः। सावित्री उवाच मामनाधृत्य योगोऽयं समारब्धो न सेत्स्यति। ऋषिरुवाच मुञ्चन्ति मुखतोज्ज्वाला दग्धुकामाचराचरम्। शशाप स देवमुनीन् जडायोपं भविष्यथ। नियुक्त्वा नधिकारां तां गायत्रीं सर्व एव यत्। ततो देव प्रणम्योच्चैः प्रार्थयामासुरुत्सुकाः। सावित्रीं सर्वजननी डलयोरैक्यतः शुभे। चलरूपा भविष्यामो नदीनदस्वरूपिणः। तथेत्युक्ते तया देव्या नदीरूपत्वमागताः। वेण्या नाम्ना महेशोऽभूत् कृष्ण कृष्ण भवन्नदी। तन्नाम्ना बभूवुस्ते सरितः सर्वदेवताः। यत्र पूर्वं विघ्नराजो नार्च्यते ज्ञानदुर्बलैः। तत्र विघ्ना भवन्त्येवं शङ्करस्य यथा पुरा। पुरत्रयवधे जाता विघ्नास्तस्या प्रपूजनात्। ब्रह्मा चिन्तां परां प्राप मखविघ्न उपस्थिते। मन्निमित्तं सुरा सर्वे धुनीरूपमुपागताः। विमानं सर्वलोकेषु गमितः केन कर्मणा। सङ्कल्पबाधश्च कथम् अद्य प्राप्तो दुरत्ययः।
विघ्नहर्ता जगन्नाथो न स्मृतो न च वार्चितः सर्वेषां चैव देवानां यतो मोहः समाविशत् तं प्रसन्नं करिष्यामि ततो यज्ञो भविष्यति एवं यावच्चिन्तयते ब्रह्मा तावत् सुराङ्गनाः देवान् वै तादृशान्यात्वा समीयोर्ब्रह्मणोऽन्तिकम् पुलोमजा च गिरिजा छायापि कमलापि च अन्या अपि समुच्चस्तं सर्वास्ता कमलाननम् कथं यज्ञसमारम्भे मान्यानो मानिता कथम् नापूजी च कथं विघ्नहर्ता पूर्वं गजाननः त्वयि विस्मरणं चैव न वा स्मारीसुरैः कथम् किमस्माभिरनुष्ठेयं देवैर्वा जलरूपिभिः कं याम शरणं देव त्वद्रुते कमलोद्भव इति मासां वचः श्रुत्वा मा भयं कुरुतेति कः तावुवाच यजिष्येऽहं यथा सर्वं भवेच्छुभम् किमसाध्यं हि भक्तानां सुप्रसन्ने गजानने सर्वाकुरुध्वं तद्भक्तिं स वः सर्वप्रियं चरेत् प्रसादयिष्येऽहमपि जगदीशं विनायकम् अनादिनिधनं देवं सर्वकारणकारणम् इत्युक्तास्ता गता दूरं देशं कर्णाटकं शुभम् मन्दारमूलं विघ्नेशं स्थित्वा ध्यातुं नदीरिताः रामेण स्थापितं पूर्वं वक्रतुण्डेति नामतः मध्वरैर्विजयी रामो हत्वा राक्षसपुङ्गवान् दशाननं च विख्यातं ययो पत्न्या निजं पदम् ते पुस्तत्र तपोघोरं सर्वास्तासुरयोषितः काचिन्नाम जपं चक्रे काचिन्मन्त्रजपं तथा काचित् पद्मासनं तस्थो ध्यायन्ति परमेश्वरम् काचित् वीरासनगता निराहारा तथा परा सम्मार्जयन्ति द्वाराणि चत्वराणि गृहाणि च प्रदक्षिणा नमस्कारैः कुर्वन्ति भक्तिमुत्तमां काचित् एकाङ्गुष्ठगता तस्थो ध्यात्वा विनायकम् काचिन्निमील्य नयने स्तोत्राण्येव पठत्तदा बहुकाले व्यतिक्रान्ते न तुतोष विनायकः तदा चिन्तां परां जग्मुः किं कुर्मः इति विह्वलाः ततः सुमनसां भारान् दूर्वा भारांस्तथा पराम् समर्प्य पुपूजुर्दैवं धूपदीपान्न काञ्चनैः मन्दारपुष्पैरन्याश्च शमीपत्रैरथा पराः नभोवाणीं ततः श्रुत्वा शमीपत्रं विना विभुः न सन्तुष्येदिति तदा सर्वा एव शमीदलैः पुपूजु परया भक्त्या देवदेवं गजाननं ततः परमकारुण्यात् सुप्रसन्न शमीदलैः
आविरासीत् पुरस्तासां लसच्चारो चतुर्भुजः किरीटकेयूरधरो हारकुण्डलमण्डितः लम्बकर्णो लसद्गण्डो विषाणद्वयमण्डितः सिद्धिबुद्धियुतश्चाको वाहनपीतवस्त्रवान् सर्वास्ता ददृशुर्देवं कोटिसूर्यसमप्रभं निमील्य नयने नेमोर्दण्डवत् पृथिवीतले तुष्टुवुस्ताकरपुटं कृत्वा सौम्य महाव्रतम् अतिप्रसन्नवदनाः परमानन्दनिर्भराः अतिप्रसन्नवदनाः परमानन्दनिर्भराः इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते 36तमोऽध्यायः।